शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे षोडशोऽध्यायः। ब्रह्मोवाच इति तद्गृणतां तेषां मुनीनां योगधर्मिणां प्रतिनन्द्य जगाद इदं विकुण्ठनिलयः विभुः। श्रीभगवानुवाच एतौ तौ पार्षदौ मह्यं जयो विजय एव च कदर्थीकृत्य मां यद्वः बह अक्राताम् अतिक्रमं यः तु एतयोः धृतः दण्डः भवद्भिः माम् अनुव्रतैः स एव अनुमतः अस्माभिः मुनयः देवहेळनात् तद्वः प्रसादयामि अद्य ब्रह्मदैवं परं हि मे तद्धि इति आत्मकृतं मन्ये यः स्वपुंभिः असत्कृताः यत् नामानि च गृह्णाति लोकः भृत्ये कृत आगसि सः असाधुवादः तत्कीर्तिं हन्ति त्वचम् इव आमयः यस्य अमृत अमल यशः श्रवण अवगाहः सद्यः पुनाति जगद् अश्वपचात् विकुण्ठः सः अहं भवद्भ्यः उपलब्ध सुतीर्थ कीर्तिः छिन्द्यां स्वबाहुम् अपि वह प्रतिकूलवृत्तिं यत् सेवया चरणपद्म पवित्ररेणुं सद्यः क्षत अखिलमलं प्रतिलब्धशीलं न श्रीः विरक्तम् अपि मां विजहाति यस्याः प्रेक्षालवार्थ इतरे नियमान् वहन्ति न अहं तथाद्मि यजमान हविः विताने च्योत घृत प्लुतम् अदन् हुतभुन्मुखेन यद्ब्राह्मणस्य मुखतः चरतः अनुघासं तुष्टस्य मयि अवहितैः निजकर्मपाकैः येषां बिभर्मि अहम् अखण्ड विकुण्ठयोग मायाविभूतिः अमल अङ्घ्रिरजः किरीटैः विप्रान् तु को न
विषहेत यद् अर्हणाम्भः सद्यः पुनाति सः चन्द्रललामलोकान् ये मे तनूः द्विजवरान् दुहतीः मदीया भूतानि अलब्धशरणानि च भेदबुद्ध्या द्रक्ष्यन्ति अघक्षतदृशः हि अहिमन्यवः तान् गृध्रा रुषा मम कृषन्ति अधिदण्डनेतुः ये ब्राह्मणान् मयि धिया क्षिपतः अर्चयन्तः तुष्यद् हृदः स्मितसुधाः उक्षितपद्मवक्त्राः वाण्या अनुरागकलया आत्मजवद् गृह्णन्तः सम्बोधयन्ति अहम् इव अहम् उपाहृतः तैः तन्मे स्वभर्तुः अवसायम् अलक्षमाणौ युष्मद् व्यतिक्रमगतिं प्रतिपद्य सद्यः भूयः मम अन्तिकम् इतां तद् अनुग्रहो मे यत्कल्पताम् अचिरतः भृतयोः विवासः ब्रह्मोवाच अथ तस्य उशतीं देवीं ऋषिकुल्यां सरस्वतीं न अस्वाद्य मन्युदष्टानां तेषाम् आत्म अपि अतृप्यत सतीं व्यादाय शृण्वतः लघ्वीं गुरु अर्थगह्वरां विगाह्य अगाध गम्भीरां न विदुः तद् चिकीर्षितं ते योगमायया आरब्ध पारमेष्ठ्य महोदयं प्रोचुः प्राञ्जलयो विप्राः प्रहृष्टाः क्षुभितत्वचः ऋषय ऊचुः न वयं भगवन् विद्मः तव देव चिकीर्षितं कृतः मे अनुग्रहः च इति यद्ध्यक्षः प्रभाषसे ब्रह्मण्यस्य परं दैवं ब्राह्मणाः किल ते प्रभो विप्राणां देवदेवानां भगवान् आत्मदैवतम् त्वत्तः सनातनः धर्मः रक्ष्यते तनुभिः तव धर्मस्य परमः गुह्यः निर्विकारः भवान् मतः तरन्ति हि अञ्जसा मृत्युं निवृत्ता यद् अनुग्रहात् योगिनः स भवान् किं स्विद् अनुगृह्येत यत्परैः यं वै विभूतिः उपयाति अनुवेलमन्यैः अर्थिभिः स्वशिरसा धृतपादरेणुः धन्य अर्पित अङ्घ्रितुलसी नवदाम धाम्नो लोकं मधुव्रतपतेः इव कामयाना यः तां विविक्तचरितैः अनुवर्तमानां न अत्याद्रियत् परमभागवत प्रसङ्गः सत्वं द्विज अनुपथ पुण्यरजः पुनीतः श्रीवत्स लक्ष्म किमगा भगभाजनः त्वं धर्मस्य ते भगवतः त्रियुग त्रिभिः स्वैः पद्भिः चराचरमिदं द्विजदेवता अर्थं नूनं भृतं तद् अभिघाति रजः तमः च सत्त्वेन नो वरदया तनुवा निरस्य
न त्वं द्विज उत्तमकुलं यद् इह आत्मगोपं गोप्ता वृषः स्वर्हणेन ससूनृतेन तर्हि एव नङ्क्ष्यति शिवः तव देवपन्था लोकः अग्रहीष्यद् ऋषभस्य हि तत्प्रमाणम् तत् ते अनभीष्टम् इव सत्त्वनिधेः विधित्सोः क्षेमं जनाय निजशक्तिभिः उद्धृता अरेः न एतावता अधिपतेः बत विश्वभर्तुः तेजः क्षतं तु अवनतस्य सते विनोदः यं वानयोः दमम् अधीश भवान् विधत्ते वृत्तिं नु वा तद् अनुमन्महि निर्व्यलीकम् अस्मासु वा य उचितो ध्रियतां स दण्डो ये अनागसौ वयम् उङ्क्ष्महि किल्बिषेण श्रीभगवानुवाच एतौ सुर इतरगतिं प्रतिपद्य सद्यः संरम्भ संभृत समाधि अनुबद्धयोगौ भूयः सकाशम् उपयास्यत आशु यो वः शापः मया एव निमितः तद् अवैत विप्राः ब्रह्मोवाच अथ ते मुनयः दृष्ट्वा नयन आनन्दभाजनं वैकुण्ठं तद् अधिष्ठानं विकुण्ठं च स्वयं प्रभं भगवन्तं परिक्रम्य प्रणिपत्य अनुमान्य च प्रतिजग्मुः प्रमुदिताः शंसन्तः वैष्णवीं श्रियं भगवान् अनुगौ अह यातं मा भैष्टम् अस्तुषं ब्रह्मतेजः समर्थः अपि हन्तुं न इच्छे मतं तु मे एतत् पुरा एव निर्दिष्टं रमया क्रुद्धया यदा पुरा अपवारिता द्वारि विशन्ति मयि उपारते मयि संरम्भयोगेन निस्तीर्य ब्रह्महेळनं प्रत्येष्यतं निकाशं मे कालेन अल्पीयसा पुनः द्वास्थौ आदिश्य भगवान् विमानश्रेणिभूषणं सर्व अतिशयया लक्ष्म्या जुष्टं स्वं धिष्ण्यम् आविशत् तौ तु गीर्वाण ऋषभौ दुस्तराद् हरिलोकतः इतः श्रियौ ब्रह्मशापाद् अभूतां विगतस्मयौ तदा विकुण्ठदिषणात् तयोः निपतमानयोः हाहाकारो महान् आसीद् विमानाग्र्येषु पुत्रकाः तावेव हि अधुना प्राप्तौ पार्षदप्रवरौ हरेः दितेः जठरनिर्विष्ठं काश्यपं तेज उल्बणं तयोः असुरयोः अद्य तेजसा यमयोः हि वः आक्षिप्तं तेज एतर्हि भगवान् तद्विधित्सति विश्वस्य यः स्थितिलय उद्भव हेतुः आद्यः योगेश्वरैः अपि दुरत्यय योगमायः क्षेमं विधास्यति स नो भगवान् त्रिअधीशः तत्र अस्मदीय विमृशेन कियान् इह अर्थः इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां तृतीयस्कन्धे षोडशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे षोडशोऽध्यायः। ब्रह्मोवाच इति तद्गृणतां तेषां मुनीनां योगधर्मिणां प्रतिनन्द्य जगादेदं विकुण्ठनिलयो विभुः। श्रीभगवानुवाच एतौ तौ पार्षदौ मह्यं जयो विजय एव च कदर्थीकृत्य मां यद्वो बह्वक्रातामतिक्रमम् यस्त्वेतयोर्धृतो दण्डो भवद्भिर्मामनुव्रतैः स एवानुमतोऽस्माभिर्मुनयो देवहेलनात् तद्वः प्रसादयां यद्य ब्रह्मदैवं परं हि मे तद्धीत्यात्मकृतं मन्ये यत्स्वपुंभिरसत्कृताः यन्नामानि च गृह्णाति लोको भृत्ये कृतागसि सोऽसाधुवादस्तत्कीर्तिं हन्ति त्वचमिवामयः यस्यामृतामलयश्रवणावगाहः सद्यः पुनाति जगदाश्वपचाद्विकुण्ठः सोऽहं भवद्भ्य उपलब्ध सुतीर्थकीर्तिः छिन्द्यां स्वबाहुमपि वः प्रतिकूलवृत्तिं यत्सेवया चरणपद्मपवित्ररेणुं सद्यः क्षताखिलमलं प्रतिलब्धशीलं न श्रीर्विरक्तमपि मां विजहाति यस्याः प्रेक्षाळवार्तयितरे नियमान् वहन्ति नाहं तथाद्मि यजमानहविर्विताने चोतद्घृतप्लुतमदन्हुतभुङ्मुखेन यद्ब्राह्मणस्य मुखतश्चरतोऽनुघासं तुष्टस्य मय्यवहितैर्निजकर्मपाकैः येषां बिभर्म्यहम् अखण्डविकुण्ठयोगमाया विभूतिरमलाङ्घ्रिरजत्किरीटैः विप्रांस्तु को न विषहेत यदर्हणाम्भः सद्यः पुनाति सह चन्द्रललामलोकान् ये मे तनूर्द्विजवरान् दुहतीर्मदीया भूतान्यलब्धशरणानि च भेदबुद्ध्या द्रक्ष्यन्त्यघक्षतदृशो ह्यहिमन्यवस्तान् गृध्रारुषा मम कुशन्त्यधिदण्डनेतुः ये ब्राह्मणान् मयि धिया क्षिपतोर्चयन्तः तुष्यधृदः स्मितसुधोक्षितपद्मवक्त्राः वाण्यानुरागकलया आत्मजवद्गृह्णन्तः सम्बोधयन्त्यहमिवाहमुपाहृतस्तैः तन्मे स्वभर्तुरवसायमलक्षमाणौ युष्मद्व्यतिक्रमगतिं प्रतिपद्य सद्यः भूयो ममान्तिकमितां तदनुग्रहो मे यत्कल्पतामचिरतो भृतयोर्विवासः ब्रह्मोवाच अथ तस्योषतीं देवीं ऋषिकुल्यां सरस्वतीं नास्वाद्यमन्युदष्टानां तेषामात्माप्यतृप्यत सतीं व्यादाय शृण्वन्तो लघ्वीं गुर्वर्थगह्वरां विगाह्यागाधगम्भीरां न विदुस्तच्चिकीर्षितम् ते योगमायया आरब्ध
पारमेष्ठ्यमहोदयं प्रोचुः प्राञ्जलयो विप्राः प्रहृष्टाः क्षुभितत्वचः ऋषय ऊचुः न वयं भगवन् विद्मः तव देव चिकीर्षितं कृतो मेऽनुग्रहश्चेति यदध्यक्षः प्रभाषसे ब्रह्मण्यस्य परं दैवं ब्राह्मणा किल ते प्रभो विप्राणां देवदेवानां भगवानात्मदैवतं त्वत्तः सनातनो धर्मो रक्ष्यते तनुभिस्तव धर्मस्य परमो गुह्यो निर्विकारो भवान्मतः तरन्ति ह्यञ्जसा मृत्युं निवृत्ता यदनुग्रहात् योगिनः स भवान् किं स्विद् अनुगृह्येत यत्परैः यं वै विभूतिरुपयात्यनुवेलमन्यैः अर्थार्थिभिः स्वशिरसा धृतपादरेणुः धन्यार्पिताङ्घ्रितुलसी नवदामधाम्नो लोकं मधुव्रतपतेरिव कामयाना यस्तां विविक्तचरितैरनुवर्तमानां नात्याद्रियत्परमभागवतप्रसङ्गः सत्त्वं द्विजानुपथपुण्यरजः पुनीतः श्रीवत्सलक्ष्मकिमगा भगभाजनस्त्वं धर्मस्य ते भगवतस्त्रियुगस्त्रिभिः स्वैः पद्भिश्चराचरमिदं द्विजतेवतार्थं नूनं भृतं तदभिघाति रजस्तमश्च सत्त्वेन नो वरदया तनुवानिरस्य न त्वं द्विजोत्तमकुलं यदिहात्मगोपं गोप्ता वृषः स्वर्हणेन ससूनृतेन तर्ह्येव नङ्क्ष्यति शिवस्तव देवपन्था लोको ग्रहीष्यदृषभस्य हि तत्प्रमाणम् तत्तेन भीष्टमिव सत्त्वनिधेर्विदित्सोः क्षेमं जनाय निजशक्तिभिरुद्धृतारेः नैतावतात्र्यधिपतेर्बत विश्वभर्तुः तेजः क्षतं त्ववनतस्य सते विनोदः यं वानयोर्दममधीश भवान् विधत्ते वृत्तिं नु वा तदनुमन्महि निर्व्यलीकम् अस्मासु वाय उचितो ध्रियतां सदण्डो येनागसौ वयममुङ्क्ष्महि किल्बिषेण श्रीभगवानुवाच एतौ सुरेतरगतिं प्रतिपद्य सद्यः संरम्भसंभृतसमाद्यनुबद्धयोगौ भूयः सकाशमुपयास्यत आशुयो वः शापो मयैव निमितस्तदवैतविप्राः ब्रह्मोवाच अथ ते मुनयो दृष्ट्वा नयनानन्दभाजनं वैकुण्ठं तदधिष्ठानं विकुण्ठं च स्वयं प्रभं भगवन्तं परिक्रम्य प्रणिपत्यानुमान्य च प्रतिजग्मुः प्रमुदिताः शंसन्तो वैष्णवीं श्रियम् भगवाननुगावाह यातं मा भैष्टमस्तुषं ब्रह्मतेजः समर्थोऽपि हन्तुं नेच्छेमतं तु मे एतत्पुरैव निर्दिष्टं रमया क्रुद्धया यदा पुरापवादिताद्वारी विशन्ति मय्युपारते मयि संरम्भयोगेन निस्तीर्य ब्रह्महेलनं प्रत्येष्यतं निकाशं मे कालेनाल्पीयसा पुनः द्वास्थावादिश्य भगवान् विमानश्रेणिभूषणं सर्वातिशयया लक्ष्म्या जुष्टं स्वं धिष्ण्यमाविशत्
तौ तु गीर्वाणऋषभौ दुस्तराद्धरिलोकतः हतः श्रियौ ब्रह्मशापादभूतां विगतस्मयौ तदा विकुण्ठदिषणात्तयोर्निपतमानयोः हाहाकारो महानासीद्विमानाग्रेषु पुत्रकाः तावेव ह्यधुना प्राप्तौ पार्षदप्रवरौ हरेः दितेर्जठरनिर्विष्टं काश्यपं तेज उल्बणम् तयोरसुरयोरद्य तेजसा यमयोर्हि वः आक्षिप्तं तेजयेतर्हि भगवांस्तद्विधित्सति विश्वस्य यस्थितिलयोद्भवहेतुराद्यो योगेश्वरैरपि दुरत्यययोगमायः क्षेमं विधास्यति स नो भगवांस्त्र्यधीशः तत्रास्मदीयविमृशेन कियानिहार्थः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षोडशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गो